ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 16 श्लोका 3। दैत्यं दैत्यं सहस्रकवचं सहस्रकवचं कवचैः परीतं कवचैः परीतं। दैत्यं सहस्रकवचं कवचैः परीतं। दैत्यं सहस्रकवचं कवचैः परीतं। साहस्रवत्सरतपः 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 समर अभिलव्यैः समर अभिलव्यैः। साहस्रवत्सरतपः समर अभिलव्यैः साहस्रवत्सरतपः समर अभिलव्यैः। पर्याय निर्मिततपः पर्याय निर्मिततपः समरौ समरौ। पर्याय निर्मिततपः समरौ पर्याय निर्मिततपः समरौ भवन्तौ भवन्तौ। पर्याय निर्मिततपः समरौ भवन्तौ पर्याय निर्मिततपः समरौ भवन्तौ। शिष्ट एककङ्कटम् अमुं शिष्ट एककङ्कटममुं शिष्टैककङ्कटममुं शिष्टैककङ्कटममुं न्यहतां सलीलं न्यहतां सलीलं। शिष्टैककङ्कटममुं न्यहतां सलीलं शिष्टैककङ्कटममुं न्यहतां सलीलं। पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलं पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलं। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यै। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः। पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलं पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलं। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यै। पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलं। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः। पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलं। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः। पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम्। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः। पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम्।